स्वाहा वेणघोषेण आन्त्यायनाय स्वाहान्त्याय भौवनाय स्वाहा भुवनस्य पतये स्वाहा धिपतये स्वाहा प्रजापतये स्वाहा जज्ञेन कल्पताम् सोमश्च यजुश्च ऋश्च सामश्च बृहच्च रतन्तरञ्च स्वर्देवः बृहस्पतिर्मे तद्दधातु षण्णो भवतु भुवनस्य जस्पतिः ॐ तस्य जो प्रेखदाज्यम् पशुंस्ताश्चक्रे वारथानाम् अद्य वोचदधिवक्ता प्रथमो दैव्यो भिखक अहेष्ट सर्वाय च नमः प्रपत्तिने च व्युत्पकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय वसान आखो बिभ्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्रस्राम्बिकया